नमस्कार मित्रों, मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। मित्रों, मेरे चैनल पे यदि आप पहली बार आए हों तो मेरे चैनल को आप सब्सक्राइब लाइक कर लें, जिससे कि गुरुजनों का विशिष्ट व्याख्यान, शास्त्रों का पंक्तिशः अध्ययन का वीडियो जैसे ही हम अपलोड करें वो तत्क्षण आपको नोटिफिकेशन के रूप में प्राप्त हो जाए। अपने इष्ट मित्रों को भी वीडियो शेयर करें जो संस्कृत अनुरागी हैं, जो विश्वविद्यालय महाविद्यालय के जो छात्र हैं, उन सबको, जो प्रतियोगी छात्र हैं, सबको इस अधिक से अधिक लोगों के पास लाभ मिले। मित्रों, आज के जो विशिष्ट वक्ता हैं, उस विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल की तरफ से, अपने पूरी टीम की तरफ से उनका हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए मित्रों, हम चलते हैं एक विशिष्ट व्याख्यान की तरफ। धन्यवाद मित्रों। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं सर्वेभ्यः प्रणामाः। इष्टे प्रवृत्तिः अनिष्टे निवृत्तिः इति स्वभाव एव प्राणिनाम्। इष्टानिष्टे च सुखदुःखे एव। अतः सर्वेपि प्राणिनः सुखं वाञ्छन्ति, दुःखान् निवृत्त्युपायं च चिन्तयन्ति। किन्तु लौकिकेन उपायेन सुखस्य प्राप्तिः दुःखस्य निवृत्तिर्वा न संभवति। लौकिकोपायमाश्रित्य ये जनाः सुखं वाञ्छन्ति ते अन्तो गत्वा दुःखमेव अवाप्नुवन्ति। अतः परमकारुणिकाः ऋषिः प्राणिनः नानाविधदुःखेभ्यः उद्धर्तुं तत्तच्छास्त्रं प्रणिजगाद। तेषु शास्त्रेषु अन्यतमं वर्तते व्याकरणशास्त्रम्। अतः एव शब्दानुशासनं शब्दशास्त्रम् इति व्यवह्रियते अस्माभिः। अस्य व्याकरणशास्त्रस्य मोक्षोपायत्वं भगवता भर्तृहरिणा स्वकीये वाक्यपदीये ग्रन्थे प्रत्यपादि यत् इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणाम् इयं सा मोक्षमानानाम् अजिह्वा राजपद्धतिः इति। इदं व्याकरणशास्त्रं मोक्षमानानां पुरुषाणाम् अजिह्वा राजपद्धतिः इति भर्तृहरेः तात्पर्यम्। अस्य व्याकरणशास्त्रस्य मूलम् उपजीव्यं भवति 14 सूत्राणि। एतानि 14 सूत्राणि आधारीकृत्यैव भगवता पाणिनिना व्याकरणशास्त्रं कृतं वर्तते। अस्मिन् 14 सूत्रात्मके वर्णसमुदाये काश्चन जिज्ञासाः भवन्ति। तासां जिज्ञासानां समाधानं तत्तदाचार्यैः नागेशभट्टप्रभृतिभिः कृतं वर्तते। तासु जिज्ञासासु अयमपि एका जिज्ञासा यत् ऐवुणु इत्यादौ प्रत्येकम् अकारादिभ्यः कारप्रत्ययः कुतो न इति। अधुना अस्मिन् आमुखपटले ऐवुणु इत्यादौ प्रत्येकं वर्णेभ्यः कारप्रत्ययः कुतो न इति अमुं विषयम् आधारीकृत्यैव यथामति यथाकालं वाक्यार्थः उपस्थापयिष्यते मया। शास्त्राणां स्वीय उद्देश्यतावच्छेदकावच्छिन्ने एव प्रवृत्तिः इति सुविदितमेव विदुषाम्। यथा इको एनचि इति शास्त्रस्य उद्देश्यतावच्छेदकावच्छिन्नं वर्तते अजव्यवहितपूर्वत्वविशिष्ट इक्त्वावच्छिन्न इक्पदबोध्यः। यथा सुधि उपास्यः इत्यादौ अजव्यवहितपूर्वत्वविशिष्ट इक्त्वावच्छिन्न इक्पदबोध्यत्वम् अस्ति इत्यतः इको एनचि इति शास्त्रस्य प्रवृत्तिर्भवति। उपेन्द्रः इत्यादौ
अजव्यवहितपूर्वत्वविशिष्ट इक्त्वावच्छिन्न इक्पदबोध्यत्वं नास्ति इत्यतः इको नचि इति शास्त्रस्य प्रवृत्तिर्न भवति इति सुविदितमेव भवतां विद्वद्वर्याणां। तद्वत् वर्णात्कारः इति वार्तिकस्य किमुद्देश्यतावच्छेदकं यदवच्छिन्ने अस्य शास्त्रस्य प्रवृत्तिर्भवति इति विचारः अवश्यं कर्तव्यः। अतः ऐउण् इत्यादौ प्रत्येकं वर्णेभ्यः कारप्रत्ययस्य प्राप्तेः उपपादनात् पूर्वं प्रथमं वर्णात्कारः इति वार्तिकस्य अर्थः निरूपणीयः इति धिया प्रथमं वर्णात्कारः इति वार्तिकस्य अर्थः निरूप्यते, येन तस्य उद्देशितावच्छेदकं किम् इति ज्ञानं भवति अस्माकं। ज्ञाने सति शास्त्रस्य कुत्र प्रवृत्तिः कुत्र न प्रवृत्तिः इति आञ्जस्येन ज्ञातुं शक्यते। वर्णात्कारः इत्यत्र वर्णादिति पञ्चम्यन्तं पदं कार इति प्रथमान्तं पदं वर्तते। अतः वर्णात् कारप्रत्ययः भवति इति सामान्यतोऽर्थः। एतादृशार्थस्वीकारे घटघटकगकारादिभ्यः अपि कारप्रत्ययापत्तिः स्यात्, यतोहि घटघटकगकारादयः वर्णाः सन्ति इत्यतः तेभ्यः अपि कारप्रत्ययः स्यात्। अतः वर्णात्कारः इत्यस्य अन्यः अर्थः क्रियते यत् वर्णबोधकात् कारप्रत्ययः इति। इदानीं घटघटकगकारादिभ्यः कारप्रत्ययापत्तिर्नास्ति, यतोहि यद्यपि घटघटकगकारादयः वर्णाः सन्ति तथापि ते वर्णबोधकाः नास्ति, किन्तु कम्बुग्रीवादिमत् पदार्थबोधकाः एव इत्यतः घटघटकगकारादिभ्यः कारप्रत्ययापत्तिर्नास्ति। ऐउण् इत्यत्र तु अकारादयः वर्णबोधकाः सन्ति इत्यतः तेभ्यः कारप्रत्ययापत्तिः स्यात्। तत्र कारप्रत्ययः कुतो न इति प्रश्ने नागेशभट्टैः स्वकीयशेखरग्रन्थे बाहुलकात् कारप्रत्ययोऽपि न इति उत्तरं दत्तं वर्तते। अधुना वर्णात्कारः इत्यस्य अर्थः कृतः वर्णबोधकात् कारप्रत्ययः इति। एतादृशार्थस्वीकारे नीप् शब्दात् टाप् शब्दात् च कारप्रत्ययापत्तिः स्यात्, यतोहि ऋन्नेभ्यो नीप् इत्यनेन नीप् प्रत्ययः विधीयते। अयं नीप् शब्दः वर्तते इत्यतः अनुबन्धविनिर्मुक्तपदार्थोपस्थितिर्भवति। अतः नीप् शब्दबोध्यः भवति ईकारः। सः वर्णः अस्ति इत्यतः ईकारः वर्णः अस्ति, तद्बोधकं नीप् शब्दः अस्ति इत्यतः नीप् शब्दादपि कारप्रत्ययापत्तिः स्यात्। एवं टाप् शब्दादपि कारप्रत्ययापत्तिः स्यात्। नीप्कारः टाप्कारः इति अनिष्टे रूपे सिद्ध्यतः तदर्थं वर्णात्कारः इत्यस्य अन्यः अर्थः क्रियते वर्णत्वव्याप्य धर्मावच्छिन्नबोधकात् कारप्रत्ययः इति। अधुना एतादृशार्थस्वीकारे नीप् शब्दात् टाट् शब्दात् च न कारप्रत्ययापत्तिः, यतोहि नीब् इत्यत्र नकारः वर्णः अस्ति, ईकारः वर्णः अस्ति, पकारः वर्णः अस्ति, परन्तु नीब् इति समुदाये वर्णत्वं नास्ति, यतोहि नीब् इति वर्णः नास्ति, वर्णसमुदायः एव। अतः नीब् इत्यत्र वर्णः नास्ति। इदानीं वर्णत्वव्याप्यत्वं नाम वर्णत्वाभावाधिकरणनिरूपित वृत्तित्वाभाववत्वं।
नीप्त्वं वर्णत्वव्याप्यो धर्मः नास्ति, यतोहि वर्णत्वाभावाधिकरणः भवति। नीपिति तन्निरूपितवृत्तित्वमेव नीप्त्वे अस्ति, वृत्तित्वाभावः नास्ति इत्यतः नीप्त्वं वर्णत्वव्याप्यो जातिः नास्ति। अतः नीप् शब्दः वर्णत्वव्याप्यधर्मावच्छिन्नबोधकः नास्ति इत्यतः नीप् शब्दात् एवमेव टाक् शब्दादपि न कारप्रत्ययापत्तिः। अधुना वर्णात्कारः इत्यस्य अर्थः क्रियते वर्णत्वव्याप्यधर्मावच्छिन्नबोधकात् कारप्रत्ययः इति। एतादृशार्थस्वीकारे इक् शब्दात् ह्रस्वादिशब्दाच्च कारप्रत्ययापत्तिः स्यात्, यतोहि इक् शब्दः इक्त्वावच्छिन्नस्य बोधकः, नाम इकारस्य बोधकः, उकारस्य बोधकः, ऋकारस्य बोधकः एवं लकारस्यापि बोधकः। अतः इदानीं वर्णत्वव्याप्यो धर्मः अस्ति इत्त्वं, तदवच्छिन्नः इकारः, तद्बोधकत्वम् इक् शब्दे अस्ति इत्यतः इक् शब्दादपि कारप्रत्ययापत्तिः स्यात्। एवमेव ह्रस्वशब्देन एकमात्रिकस्य बोधः स्यात्। एकमात्रिकत्वं वर्णत्वव्याप्यो धर्मः अस्ति, तदवच्छिन्नः अकारः, इकारः, उकारादयः। तद्बोधकत्वं ह्रस्वशब्दे अस्ति इत्यतः ह्रस्वशब्दादपि कारप्रत्ययापत्तिः स्यात्। एवमेव दीर्घशब्दात् प्लुतशब्दादपि कारप्रत्ययापत्तिः स्यात्। अतः वर्णात्कारः इत्यस्य अन्यः अर्थः क्रियते यत् वर्णत्वव्याप्यधर्मावच्छिन्नबोधकात् वर्णात् कारप्रत्ययः इति। एतादृशार्थस्वीकारे इक् शब्दात् एवं ह्रस्वादिशब्दाच्च न कारप्रत्ययापत्तिः, यतोहि यद्यपि इक् शब्दः वर्णत्वव्याप्यधर्मावच्छिन्नबोधकः भवति, किन्तु सः वर्णः नास्ति, वर्णसङ्घातरूपः एव इत्यतः इक् शब्दात् न कारप्रत्ययः। एवमेव ह्रस्वादिशब्दादपि न कारप्रत्ययः। अतः इदानीं वर्णात्कारः इत्यस्य अर्थः क्रियते वर्णत्वव्याप्य धर्मावच्छिन्नबोधकात् वर्णात् कारप्रत्ययः इति। एतादृशार्थस्वीकारे कशब्दात् कादिशब्दात् कारप्रत्ययः न स्यात् इत्यतः अव्याप्तिरूपदोषः भवति, यतोहि कशब्दः वर्णत्वव्याप्यधर्मावच्छिन्नबोधकः अस्ति, किन्तु सः वर्णरूपः नास्ति। क इति वर्णसङ्घातरूपः एव इत्यतः ककारः इत्यादि प्रामाणिकरूपं न सिद्ध्यति। अतः वर्णात्कारः इत्यस्य अन्यः अर्थः क्रियते वर्णत्वव्याप्य जात्यवच्छिन्नबोधकात् कारप्रत्ययः इति। इदानीं नीप् शब्दात् इक् शब्दात् ह्रस्वादिशब्दाच्च न कारप्रत्ययापत्तिः, यतोहि इक् शब्दः इक् पदावच्छिन्नस्य बोधकः एवं ह्रस्वशब्दः ह्रस्वपदावच्छिन्नस्य बोधकः भवति। ह्रस्वपदं नाम आनुपूर्वी भवति। आनुपूर्वी न जातिः भवति, यतोहि आनुपूर्व्याः अनित्यत्वात् जातेः नित्यत्वात्। अतः इक्त्वं न जातिः भवति इत्यतः इक् शब्दः वर्णत्वव्याप्यजात्यवच्छिन्नबोधकः न भवति। एवमेव ह्रस्वशब्दः वर्णत्वव्याप्यजात्यवच्छिन्नबोधकः न भवति इत्यतः इक् शब्दात् ह्रस्वादिशब्दाच्च न कारप्रत्ययापत्तिः। किन्तु
अधुना प्रश्नः इक्शब्दः कथम् इक्पदावच्छिन्नस्य बोधकः कथं न इत्वावच्छिन्नस्य उत्वावच्छिन्नस्य ऋत्वावच्छिन्नस्य लित्वावच्छिन्नस्य वा न बोधकः इति प्रश्नः स्यात्। तत्र उच्यते इक्शब्दः इक्पदावच्छिन्नस्यैव बोधकः इत्वावच्छिन्नस्य उत्वावच्छिन्नस्य ऋत्वावच्छिन्नस्य लित्वावच्छिन्नस्य वा न बोधकः। यतोहि यदि इक्शब्दः इत्वावच्छिन्नस्य उत्वावच्छिन्नस्य ऋत्वावच्छिन्नस्य लित्वावच्छिन्नस्य वा बोधकः स्यात् तर्हि बोध्यता अवच्छेदकतया अनेके धर्माः स्वीकर्तव्याः भवन्ति। यदि इक्शब्देन इक्पदावच्छिन्नस्यैव बोधः स्यात् तर्हि बोध्यतावच्छेदकः एकः एव धर्मः वर्तते इत्यतः इक्शब्देन इक्पदावच्छिन्नस्यैव बोधः न तु इत्वावच्छिन्नस्य ऋत्वावच्छिन्नस्य ऋत्वावच्छिन्नस्य लित्वावच्छिन्नस्य वा बोधः। एवमेव ह्रस्वशब्देनापि ह्रस्वशब्दोऽपि ह्रस्वपदावच्छिन्नस्यैव बोधकः भवति। ननु इक्शब्दः इक्पदावच्छिन्नस्य बोधकः इत्यत्र किं प्रमाणम् इति चेत् ओदिति सूत्रस्थभाष्यमेव प्रमाणम्। यतोहि तत्र हि भाष्ये गोभवत् इत्यत्र प्रकृतिभावः कुतो न इति शङ्का कृता। नाम गोभवत् इत्यत्र गोशब्दः अगौः गौः समपद्यत इत्यर्थकः त्विप्रत्ययान्तः भवति गोशब्दः। अत्र अस्य ऊर्यादि त्विडाचश्च इत्यनेन निपातसंज्ञा भवति। एवं वोत् इति सूत्रेण प्रगृह्यसंज्ञा भवति। तदनन्तरं पृथक्प्रगृह्य अचिनित्यम् इत्यनेन प्रकृतिभावः स्यात् तर्हि गो अभवत् इत्येव रूपं भवति। गोभवत् इति एङ्गः पदान्तात् अति इत्यनेन पूर्वरूपं न स्यात् इति प्रश्नः कृतः भाष्ये। तस्य समाधानं भाष्यकारैः गौणमुख्ययोः मुख्ये कार्ये सम्प्रत्ययः इति परिभाषया कृतं वर्तते। नाम वोदिति सूत्रे भाष्यकारैः गौणमुख्ययोः मुख्ये कार्ये सम्प्रत्ययः इति परिभाषायाः प्रवृत्तिः कृता वर्तते। प्रवृत्त्या च सूत्रार्थः एवं भवति। ओदन्तः मुख्यः ओदन्तः निपातः प्रगृह्यसंज्ञा स्यात् गौणः न प्रगृह्यसंज्ञा न स्यात् इत्यर्थः भवति ओदिति सूत्रस्य। इदानीं गोभवत् इत्यत्र गोशब्दस्य आरोपितगोत्ववान् अर्थः। यतोहि यः पूर्वं गौः नासीत् सः इदानीं गौः भवति इत्यर्थकः गोशब्दः इत्यतः गोशब्दः अत्र गौणः वर्तते। अतः गौणमुख्ययोः मुख्ये कार्ये सम्प्रत्ययः इति परिभाषया अत्र गोशब्दविषये ओदिति सूत्रस्य प्रवृत्तिर्नास्ति इति भाष्यकारैः उक्तम्। अधुना गौणमुख्ययोः मुख्ये कार्ये सम्प्रत्ययः इति परिभाषा विशिष्टरूपोपादाने एव प्रवर्तते। विशिष्टरूपोपादानत्वं नाम आनुपूर्व्यवच्छिन्न विषयताप्रयोजकत्वं। नाम यादृश आनुपूर्वी सूत्रे पठिता वर्तते यदि तादृश आनुपूर्वी एव लक्ष्ये आनुपूर्व्याः एव लक्ष्ये उपस्थितिः स्यात् तर्हि विशिष्टरूपोपादानत्वं भवति। अत्र भाष्यकारैः गौणमुख्यपरिभाषायाः ओदिति सूत्रे प्रवृत्तिः कृता इत्यतः अत्रापि विशिष्टरूपोपादानत्वं कस्यचित् वक्तव्यं। किन्तु ओदिति सूत्रघटक ओद् इति पदस्य विशिष्टरूपोपादानत्वं न सम्भवति। यतोहि ओदित्यस्य लक्ष्ये उपस्थितिः नास्ति। यथा अहो ईशाः इत्यादौ। इदानीं कस्य विशिष्टरूपोपादानत्वम् इति चेत् ओद् इति सूत्रे निपात एका जनान् इति सूत्रात् निपात इति पदम् अनुवर्तते।
अस्य निपातपदस्यैव इदानीं विशिष्टरूपोपादानत्वं वक्तव्यं। तत् कथम् इति चेत् निपातपदं निपातपदावच्छिन्नस्य बोधकं, नाम निपातपदावच्छिन्नं भवति अहो इत्यादि, तस्य बोधकं निपातपदम्। अतः अहो ईशः इत्यत्र आनुपूर्व्यवच्छिन्नविषयता भवति अहोनिष्ठाविषयता। तत्प्रयोजकत्वं निपातशब्दे वर्तते इत्यतः निपातशब्दे एव विशिष्टरूपोपादानत्वम् अधुना अस्ति इति भाष्यग्रन्थस्य आशयः। अधुना ओदिति सूत्रस्थभाष्यप्रामाण्यात् अस्माभिः ज्ञातुं शक्यते यत् इक्शब्देन इक् पदावच्छिन्नस्यैव बोधः भवति, न तु इत्वावच्छिन्नस्य उत्वावच्छिन्नस्य ऋत्वावच्छिन्नस्य लुत्वावच्छिन्नस्य वा न बोधः भवति इति ज्ञातुं शक्यते। एवमेव ह्रस्वशब्देनापि ह्रस्वपदावच्छिन्नस्यैव बोधः, न तु अत्वावच्छिन्नस्य उत्वावच्छिन्नस्य इति न बोधः इति ज्ञातुं शक्यते। अतः इदानीम् इक्शब्देन इक्पदावच्छिन्नस्यैव बोधः इत्यतः इक्पदं नाम आनुपूर्वी भवति। आनुपूर्व्याः जातित्वाभावात् इक्शब्दस्य वर्णत्वव्याप्य जात्यवच्छिन्नबोधकत्वं न भवति इत्यतः इक्शब्दात् न कारप्रत्ययापत्तिः। एवमेव ह्रस्वादिशब्दादपि न कारप्रत्ययापत्तिः स्यात्। अधुना वर्णात्कारः इत्यस्य अर्थः क्रियते अस्माभिः वर्णत्वव्याप्य जात्यवच्छिन्नबोधकात् कारप्रत्ययः इति। एतादृशार्थस्वीकारे तच्छब्दादपि कारप्रत्ययापत्तिः स्यात्। यतोहि तच्छब्दः बुद्धिस्तत्त्वोपलक्षित तत्तद्धर्मावच्छिन्नस्य बोधकः भवति। यथा अष्टाध्याय्यां प्रथमः वर्णः अकारः सः कण्ठस्थानजन्यः इत्यत्र तच्छब्दबोध्यः भवति अकारः। इदानीं वर्णत्वव्याप्या जातिः भवति अत्वरूपा जातिः। तदवच्छिन्नः अकारादयः। तद्बोधकत्वं तच्छब्दे अस्ति, यतोहि मदुच्छरितः तच्छब्दः अत्वावच्छिन्नं बोधयतु इति वक्तुः तात्पर्यं भवति इत्यतः वर्णत्वव्याप्य जात्यवच्छिन्नबोधकत्वं तच्छब्दे अस्ति। अतः तच्छब्दादपि कारप्रत्ययापत्तिः स्यात्। वर्णत्वव्याप्य जात्यवच्छिन्नबोधकात् कारप्रत्ययः इति वर्णात्कारः इत्यस्य अर्थस्वीकारे। अतः वर्णात्कारः इत्यस्य अन्यः अर्थः क्रियते यत् वर्णत्वव्याप्य जातिविशिष्टात् कारप्रत्ययः इति। तत्र जातिवैशिष्ट्यञ्च स्वावच्छिन्नबोधकत्वेन तात्पर्यविषयत्व स्वनिष्ठ शक्तिपर्याप्त्यधिकरणत्व इति उभयसम्बन्धेन जातिवैशिष्ट्यमस्ति। अत्र सम्बन्धघटकवैशिष्ट्यञ्च स्वावच्छिन्ननिरूपितत्व स्वेतरधर्मावच्छिन्न अनिरूपितत्व इति उभयसम्बन्धेन अस्ति। इदानीम् अशब्दात् समन्वयः क्रियते। इदानीं स्वपदेन वर्णत्वव्याप्य जातिः ग्राह्या, सः अत्वरूपा जातिः भवति। तदवच्छिन्नः अकारः तद्बोधकत्वेन तात्पर्यविषयत्वम् अशब्दे अस्ति, यतोहि वक्तुस्तात्पर्यं भवति मदुच्छरितः अशब्दः अत्वावच्छिन्नं बोधयतु इति। अतः अशब्दात् कारप्रत्ययः भवति। अतः अशब्दे प्रथमः सम्बन्धः गतः वर्तते। इदानीं द्वितीयः सम्बन्धः भवति स्वनिष्ठशक्तिपर्याप्त्यधिकरणत्वरूप
स्वनिष्ठशक्तिपर्याप्त्यधिकरणत्व इति। अत्र सम्बन्धघटकवैशिष्ट्यं स्वावच्छिन्ननिरूपितत्व इति। नाम अत्र स्वपदेन अत्वरूपा जातिः ग्राह्या, तदवच्छिन्नः भवति अकारः, तन्निरूपितत्वम् अशब्दनिष्ठशक्तौ वर्तते। एवं स्वशब्देन अकारः ग्राह्यः, स्वेतरधर्मः भवति घटत्वं, तदवच्छिन्नः घटः, तदनिरूपितत्वमपि अशब्दनिष्ठशक्तौ वर्तते इत्यतः इदानीम् अशब्दात् अशब्दे सम्बन्धद्वयमपि गतं वर्तते। यत् स्वावच्छिन्नबोधकत्वेन तात्पर्यविषयत्व इति, स्वविशिष्टशक्तिपर्याप्त्यधिकरणत्व इति सम्बन्धद्वयमपि अशब्दे गतं वर्तते इत्यतः अशब्दात् कारप्रत्ययः भवति। इदानीं तच्छब्दात् कारप्रत्ययः न भवति, यतोहि तत्शब्दे द्वितीयः सम्बन्धः नास्ति। नाम स्वविशिष्टशक्तिपर्याप्त्यधिकरणत्वं तत्शब्दे नास्ति, यतोहि तत्र सम्बन्धघटकवैशिष्ट्यं वर्तते स्वावच्छिन्ननिरूपितत्व, स्वेतरधर्मावच्छिन्न अनिरूपितत्व इति। तत्र तत्शब्दे स्वेतरधर्मावच्छिन्न अनिरूपितत्वं नास्ति, यतोहि स्वेतरधर्मः भवति घटत्वं, तदवच्छिन्नं भवति घटः, घट अनिरूपितत्वं तच्छब्दनिष्ठशक्तौ न वर्तते, यतोहि यदा वक्तुस्तात्पर्यं मदुच्छरितः तच्छब्दः घटत्वावच्छिन्नं बोधयतु इति, तदा तच्छब्दनिष्ठा शक्तिः घटनिरूपिता वर्तते इत्यतः तच्छब्दे स्वेतरधर्मावच्छिन्न अनिरूपितत्वं नास्ति इत्यतः तच्छब्दादपि कारप्रत्ययः न भवति। अतः इदानीं वर्णात्कारः इत्यस्य अर्थः क्रियते वर्णत्वव्याप्य जातिविशिष्टात् कारप्रत्ययः इति। जातिवैशिष्ट्यं च स्वावच्छिन्ननिरूपितत्व, स्वेतरधर्मावच्छिन्न अनिरूपितत्व इति सम्बन्धद्वयेन एतादृशार्थस्वीकारे असम्भवरूपदोषः स्यात्, यतोहि वैयाकरणानां निकाये आनुपूर्वी अपि प्रातिपदिकार्थतया अङ्गीकृता वर्तते। यतोहि विष्णुमुच्चारय इत्यादौ शङ्खचक्रगदाधारिणी उच्चारणक्रियानिरूपितकर्मत्वं न सम्भवति, यतोहि विष्णोः शङ्खचक्रगदाधारिणः विष्णोः उच्चारणं न सम्भवति इत्यतः शङ्खचक्रगदाधारिणी उच्चारणक्रियानिरूपितकर्मत्वं न सम्भवति। किन्तु उच्चारणक्रियानिरूपितकर्मत्वं विष्णुशब्दनिष्ठ आनुपूर्व्याम् एव सम्भवति इत्यतः आनुपूर्वी अपि प्रातिपदिकार्थतया अङ्गीक्रियते वैयाकरणानां निकाये। इदानीं स्वेतरत्वं सर्वत्रापि सम्भवति, यतोहि सर्वत्रापि वर्णे सम्भवति, यतोहि स्वेतरधर्मावच्छिन्न अनिरूपितत्वं कुत्रापि न सम्भवति, यतोहि स्वेतरधर्मः भवति आनुपूर्वी, तदवच्छिन्न अनिरूपितत्वं कुत्रापि न सम्भवति, यतोहि सर्वैः प्रातिपदिकैः आनुपूर्वी अपि बोध्यते इत्यतः
स्वेतरधर्मावच्छिन्न अनिरूपितत्वं कुत्रापि न सम्भवति। अत्र स्वेतरधर्मपदेन धर्मावच्छिन्नः भवति, आनुपूर्वी भवति स्वेतरधर्मावच्छिन्नः। तदनिरूपितत्वं कुत्रापि प्रातिपदिके न सम्भवति इत्यतः अत्र असम्भवरूपदोषः स्यात्। अधुना कश्चित् अवान्तरः वदति यत् शब्दे आनुपूर्वीनिरूपिता भिन्ना शक्तिः, अर्थनिरूपिता भिन्ना शक्तिः वर्तते। अतः शब्दे शब्दनिरूपिता या शक्तिः सा अर्थ अनिरूपिता भवति इत्यतः स्वेतरधर्मावच्छिन्न अनिरूपितत्वं सर्वत्रापि वर्णे सम्भवति इत्यतः न दोषः इति कश्चित् अवान्तरः वदति। तर्हि उच्यते शब्दनिरूपिता भिन्ना शक्तिः अर्थनिरूपिता भिन्ना शक्तिः इति न सम्भवति। यतोहि यदि प्रातिपदिकेन शब्दस्य शब्दार्थयोः उभयोः अपि ग्रहणम् अभीष्टं तर्हि यदि शब्दनिरूपिता भिन्ना शक्तिः अर्थनिरूपिता भिन्ना शक्तिः इति अङ्गीक्रियते तर्हि सकृदुच्चरितन्यायेन एकस्यैव बोधः स्यात्, उभयोः बोधः न स्यात् इत्यतः शब्दनिरूपिता भिन्ना शक्तिः अर्थनिरूपिता भिन्ना शक्तिः इति न सम्भवति। किञ्च न सोऽस्ति प्रत्ययो लोके शब्दानुगमादृते अनुबद्धमिव ज्ञानं सर्वं शब्देन भासते इति हरिकारिका च विरुध्येत। यतोहि सर्वस्मिन्नपि ज्ञाने शब्दाः आसन्ते एव, अतः सर्वत्रापि शब्दानुविद्धतया एव प्रतीतिर्भवति इति भर्तृहरेः तात्पर्यं भवति। यदि शब्दनिरूपिता भिन्ना शक्तिः अर्थनिरूपिता भिन्ना शक्तिः इत्यङ्गीक्रियेत तर्हि हरिकारिका विरुध्येत। अतः शब्दनिरूपिता भिन्ना शक्तिः अर्थनिरूपिता भिन्ना शक्तिः इति न सम्भवति इत्यतः सर्वत्रापि स्वेतरधर्मावच्छिन्न अनिरूपितत्वस्य असम्भवात् असम्भवरूपदोषः भवति। वर्णत्वव्याप्य जातिविशिष्टात् कारप्रत्ययः इत्यर्थस्वीकारे। तदर्थं वर्णात्कारः इत्यस्य परिष्कृतः अन्यः अर्थः कर्तव्यः। इदानीं स्वरवर्णादपि कारप्रत्ययः कर्तव्यः। सस्वरव्यञ्जनात् हकारः ककारः इत्यादि रूपसिद्ध्यर्थं सस्वरव्यञ्जनादपि कारप्रत्ययः कर्तव्यः। एवं क्वचित् शब्दादपि कारप्रत्ययः कर्तव्यः, एवकारः ओङ्कारः अलङ्कारः इत्यादि रूपसिद्ध्यर्थम्। अतः वर्णात्कारः इत्यस्य परिष्कृतः अर्थः उच्यते वर्णविशिष्टात् कारप्रत्ययः इति। वैशिष्ट्यञ्च स्वाद्यवयवकत्व स्ववृत्तिश्रावणप्रत्यक्ष विषेतावच्छेदक वर्णत्वव्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्यविषयत्व स्वविशिष्टा घटितत्व इति तृतीयसम्बन्धेन। अत्र सम्बन्धघटकवैशिष्ट्यं स्वेतरत्व स्वसमभिव्याकृत अकारेतरत्व इति उभयसम्बन्धेन। प्रथमतः हशब्दात् समन्वयः क्रियते। इदानीं हशब्दे प्रथमः सम्बन्धः वक्तव्यः यत् स्वाद्यवयवकत्व इति। अत्र स्वपदेन वर्णः ग्राह्यः। वर्णः आद्यवयवः यस्मात् तस्य भावः स्वाद्यवयवकत्वम् इत्यर्थः। अत्र ह अ इति समुदाये हकाररूपवर्णः आद्यवयवः अस्ति इत्यतः हशब्दे स्वाद्यवयवकत्वरूपप्रथमः सम्बन्धः गतः वर्तते। इदानीं द्वितीयः सम्बन्धः भवति स्ववृत्तिश्रावणप्रत्यक्षविषेतावच्छेदक वर्णत्वव्याप्य जात्यवच्छिन्नबोधकत्वेन तात्पर्यविषयत्व इति। अत्र स्वशब्देन हकारः ग्राह्यः। स्ववृत्तिश्रावणप्रत्यक्षविषेतावच्छेदक
वर्णत्वव्याप्या जातिः भवति हत्वरूपा जातिः तद्बोधकत्वेन तात्पर्यविषयत्वं हशब्दे वर्तते इत्यतः द्वितीयः सम्बन्धोऽपि हशब्दे गतः वर्तते। इदानीं तृतीयः सम्बन्धः भवति स्वविशिष्टाघटितत्व। तत्र सम्बन्ध स्वं नाम वर्णः स्वविशिष्टं यत् तेन अघटितत्व इत्यर्थः। अत्र सम्बन्धघटकवैशिष्ट्यञ्च स्वेतरत्व स्वसंभिव्याकृत अकारेतरत्व इति सम्बन्धद्वयेन। इदानीं स्वशब्देन हकारः ग्राह्यः, तदितरत्वं लकारे अस्ति इत्यतः स्वेतरत्वं लकारे अस्ति। स्वसमभिव्याकृतः स्वशब्देन पुनः हकारः ग्राह्यः, स्वसमभिव्याकृतः भवति अकारः, तदितरत्वं भवति लकारे। इदानीं स्वेतरत्व स्वसमभिव्याकृत अकारेतरत्व इति उभयसम्बन्धेन हकारविशिष्टा भवति लकारः। तद् अघटितत्वं ह इति शब्दे अस्ति, यतोहि ह अ इत्यत्र लकारः नास्ति इत्यतः स्वविशिष्टाघटितत्वमपि लकारे गतः। आहत्य त्रयः सम्बन्धोऽपि लकारे गतः इत्यतः हशब्दात् कारप्रत्ययः भवति। इदानीं तच्छब्दादपि कारप्रत्ययः न भवति। तच्छब्दादपि कारप्रत्ययस्य आपत्तिः नास्ति, यतोहि तच्छब्दे तृतीयः सम्बन्धः न वर्तते, नाम स्वविशिष्टाघटितत्वं न वर्तते। तच्छब्दे प्रथमः सम्बन्धः वर्तते, द्वितीयोऽपि सम्बन्धः वर्तते, नाम तच्छब्दे स्वाद्यवयवकत्वमस्ति। तदिति समुदाये तकाररूपवर्णः आद्यवयवः इत्यतः तच्छब्दे स्वाद्यवयवकत्वमस्ति। एवं स्ववृत्तिश्रावणप्रत्यक्षविषयतावच्छेदकवर्णत्वव्याप्यजातिः अत्वरूपा जातिः भवति। तरवच्छिन्नबोधकत्वेन तात्पर्यविषयत्वमपि तच्छब्दे अस्ति। इदानीं स्वविशिष्टाघटितत्वं तच्छब्दे नास्ति, यतोहि अत्र सम्बन्धघटकवैशिष्ट्यतया सम्बन्धद्वयम् उक्तं, यत् स्वेतरत्व स्वसमभिव्याकृत अकारेतरत्व इति। इदानीं स्वशब्देन तकारः ग्राह्यः, तदितरत्वं भवति दकारे। एवं तकारसमभिव्याकृतः भवति अकारः, स्वसमभिव्याकृत अकारेतरत्वं भवति दकारे। एवं स्वविशिष्टः भवति सम्बन्धद्वयेन दकारः। तदघटितत्वं तच्छब्दे नास्ति, तद्घटितत्वमेव तच्छब्दे अस्ति इत्यतः तच्छब्दे तृतीयः सम्बन्धः नास्ति इत्यतः तच्छब्दात् कारप्रत्ययस्य आपत्तिः न स्यात् वर्णविशिष्टात् कारप्रत्ययः इत्यर्थस्वीकारे। इदानीं प्रश्नः, एतादृशार्थस्वीकारे अशब्दादपि न कारप्रत्ययः इति, यतोहि अशब्दे स्वाद्यवयवकत्वरूप प्रथमः सम्बन्धः न वर्तते। यतोहि अशब्दे अकारः एकः एव वर्णः अस्ति इत्यतः तस्य आद्यवयवत्वं न सम्भवति इत्यतः स्वाद्यवयवकत्वरूप प्रथमः सम्बन्धः अशब्दे न वर्तते इत्यतः अशब्दादपि कारप्रत्ययः न स्यात् इति दोषः स्यात्। तर्हि उच्यते व्यपदेशिवद्भावेन अशब्दे स्वाद्यवयवकत्वं सम्भवत्येव इत्यतः स्वाद्यवयवकत्वम् अशब्दे आगतम्, अतः अशब्दादपि कारप्रत्ययः भवत्येव। इदानीम् एवकारः ओङ्कारः इत्यादौ एव उपपदात् कृधातोः घञ्प्रत्यये कृते एवकारः इति रूपं भवति। एवमेव अलङ्कारः इत्यत्रापि, अथवा बाहुलकात् एवकारः ओङ्कारः अलङ्कारः इत्यादौ कारप्रत्ययः भवति। यतोहि वर्णात्कारः इति वार्तिके रोगाख्यायां नमुलु बहुलम् इति सूत्रात् बहुलग्रहणम् अनुवर्तते। अतः
वर्णात् कारप्रत्ययः बहुलं भवति इति वार्तिकस्य अर्थः भवति। अतः बाहुलकात् एवकारः, ओङ्कारः, अलङ्कारः इत्यादौ कारप्रत्ययः भवति। इदानीम् ऐउणघटक अकारादिभ्यः अपि कारप्रत्ययस्य आपत्तिः स्यात्। तर्हि तेभ्यः कारप्रत्ययः कुतो न इति प्रश्ने नागेशभट्टैः स्वकीयशेखरग्रन्थे उच्यते बाहुलकात् कारप्रत्ययो न इति। एवम् आयोजकमहोदयान् एवम् अत्र उपस्थितान् सर्वान् विद्वर्यान् च प्रणिपत्य विरमामि। प्रणमामः।